चत्वारस्याञ्च रूपं बिन्दुरुत्तररूपं नासत्सन्धानं संहिता सन्धिः सैषा गणेशी विद्यागणकर्षिः नृत्युद्गायत्री छन्दः श्रीमहागणाधिपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। कम्पिनं देवं जगत्कारुण्यमच्युतम् आविर्भूतं च दृश्यादो प्रकृतेः पुरुषात्परम् एव दीयते स ब्रह्मभूयाय कल्पते स सर्वविघ्नेर्न भाज्यते स सर्वतः सुखमेधते स पञ्चमहापापातको पापा यो इति मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनान् यं काममधीते तं तम् अनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्धामन् सञ्जपति स विद्यावान् भवति। यस्ते मन्यो ॐ यस्ते मन्यो विदद्भद्रसायक सह वोजः पुष्यति विश्वमानुषुक च विश्वावसूनान्याभरा त्वन्नः त्वं हि मन्यो अभिभूत्यो स्वयं भूर्भामो अभिमातिषः विश्वचर्षणि सह सहुरिस्सारत्ना सोजः स्मृतनासुधेः अभागः सन्नम परेतो अस्मिन् तव कृत्वा तविषस्य प्रचेतः तं त्वा मन्यो अकृतुर्जिहीलां स्वादुर्नोर्बल ध्येयामेहि अयं ते अस्युपमे हर्वाद्रचेति चेन्सहुरे विश्वधायुः मन्यो वज्रिणभिमामा पववृत्स्वः वदस्योन्मृतमोऽध्यापे अभिप्रेहि दक्षिणतो मेधा वृत्राणि जङ्घना बभूरि जुहोमि ते धनुर्णमृध्वाग्र मुखावुपां सुप्रथमाप्यभावा त्वया मन्यो सरथमारुजन्तो हर्षमानसो धृषित मरुत्वः तिग्मश्वयुधाः संशिशाना अभिप्रयन्तु नरो सहत्वमन्यो अभिमादिमस्म रुजन्मृढन् प्रमृणन् प्रेहि शत्रु जयाय कृण्महे कं मन्योऽधिपा भवे प्रियाधनस्य पुरुभूतसंसृजी संसृष्टं धनमभयं समाकृत मस्मभ्यं दत्तां वरुणस्य मन्युः भियं। नराय केसरी सुताय मारुति रामभक्त कपिवरेण्य नीकु हारति। वानराय केसरी सुताय मारुति रामभक्त कपिवरेण्य नीकु हारति। अखंड दिव्य तेजमूर्ति वे मारुति वीरशूर जय कुरु माधु भारती। प्रलयकाल प्रज्वला प्रताप मारुति ब्रह्मग्रह बंधनाय नीकु हारति। प्रलयकाल प्रज्वला प्रताप मारुति ब्रह्मग्रह बंधनाय नीकु हारति। अखंड दिव्य तेजमूर्ति वे मारुति वीरशूर जय कुरु माधु भारती। वायुपुत्र रुद्र रूप मारुति सौभाग्यमुलसगुमय्य नीकु हारति। वायुपुत्र रुद्र रूप मारुति सौभाग्यमुलसगुमय्य नीकु हारति। अखंड दिव्य तेजमूर्ति वे मारुति वीरशूर जय कुरु माधु भारती। गंधमादनाद्रिवास मारुति पंचाननाय भीमाय नीकु हारति। गंधमादनाद्रिवास मारुति पंचाननाय भीमाय नीकु हारति। अखंड दिव्य तेजमूर्ति वे मारुति वीरशूर जय कुरु माधु भारती। सुप्रभात सेवलोन नीकु मारुति प्रभात पूज सेतुमय्य नीकु हारति। सुप्रभात सेवलोन नीकु मारुति प्रभात पूज सेतुमय्य नीकु हारति। अखंड। తేజమూర్తివే మారుతి వీరశూరగై కొనుమా మాధుహారతి. అఖండ దివ్య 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 తేజమూర్తివే మారుతి వీరశూరగై కొనుమా మాధుహారతి. జై శ్రీ రామభక్త వీరాంజనేయ స్వామికి జై. శ్రీ ఆంజనేయం శ్రీరామదూతం శిరసా నమామి. భజే బ్రహ్మతేజం భజే రుద్రరూపం భజేహం భజేహం. महावीर जय वायुनंदन राम भक्त हनुमा जय जय धीरा जगदोद्धार राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा जय जय धीरा जगदोद्धार राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा जय जय धीरा जगदोद्धार राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा जय जय धीरा जगदोद्धार राम भक्त हनुमा। सद्गुणशीलाश्रित जनपाल राम भक्त हनुमा वानर वीरा अंजनी तनया राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा जय जय धीरा जगदोद्धार राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा जय जय धीरा जगदोद्धार राम भक्त हनुमा। महावीर भजरंग बलि सद्ब्रह्मचारी हनुमा मारुति नंदन पाप विभंजन राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा जय जय धीरा जगदोद्धार राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा जय जय धीरा जगदोद्धार राम भक्त हनुमा। चंड प्रताप राक्षसनाश राम भक्त हनुमा। भीम स्वरूपा धैर्य प्रतापा राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा। जय जय धीरा जगदोद्धारा राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा। जय जय धीरा जगदोद्धारा राम भक्त हनुमा। भूत प्रेत पिशाच भंजन राम भक्त हनुमा। लंका गमना सूक्ष्म स्वरूपा राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा। जय जय धीरा जगदोद्धारा राम भक्त हनुमा। महावीर जय वायुनंदन राम भक्त हनुमा। जय जय धीरा जगदोद्धारा राम भक्त हनुमा। अयं मुहूर्तः सुमुहूर्तमस्तु। यदि भुवनारूपाभ्यारणं सर्वतो जयमङ्गलम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं ममः। श्रीरामं श्रीरामं दक्षिणदिग्भागे षष्टिनाम संवत्सरामध्ये जयनाम संवत्सरे उत्तरायणे क्षेमस्थैर्य धैर्य विजय कल्पना नामदेवत्याः अभय आरोग्य ऐश्वर्य पुष्पाणि यच्छति। क्षेमस्थैर्य धैर्य विजय विद्याभयारोग्य ऐश्वर्यायुष्य धर्मार्थानां कार्यमोक्ष चतुर्विधफलपुरुषार्थसिद्ध्यर्थं श्रीमहागणाधिपतिदेवतानुग्रहफलसिद्ध्यर्थं वैराग्य सिद्ध्यर्थं भूत प्रेत पिशाच शाकिनी शाकिनी इत्यादि उपद्रवाणां निवारणार्थं दोष निवारण सिद्ध्यर्थं आदित्यादि नवग्रह स्वरूप नवग्रहाणाम् आनुकूल्यता फल सिद्ध्यर्थं श्री हनुमत् सीता लक्ष्मण भरत शत्रुघ्न श्री रामचंद्र मूर्ति अनुग्रह फल सिद्ध्यर्थं वरसिद्धि विनायक स्वामी देवता अनुग्रह फल सिद्ध्यर्थं अनुग्रह फल सिद्ध्यर्थं यथाशक्ति हनुमत् जयंती पर्वदिने शुभ नक्षत्रे युक्तायां शुभ नक्षत्रे शुभ योगे शुभ तत्र स्थितो ब्रह्म मध्ये मातृगणात्मकः वृक्षौ दुराकरकः आवाय सर्वेभ्यो श्री महागणाधिपतये नमयामि आवाहय साक्षात् गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुत ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि। ॐ पाणाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा। वेदं गुरुमहान्तम् आदित्यवर्णं तमसुभारे सर्वाणि रूपाणि निचित्य धीराः नामानि वृत्वा అభివదన్యలార్థే. మహాగణాధిపతికి ఇచ్చినటువంటి హారతిని అందరూ కలగలుగుతుంది. సర్వవిఘ్న నివారణకు వినాయక స్వామి యొక్క ఆశీర్వాదం తీసుకోవడానికి ప్రథమ పూజ్యుడు ఆది పూజ్యుడు అయినటువంటి వినాయక స్వామి యొక్క వినాయక స్వామి యొక్క ఆశీర్వచనం పొందడానికి మీరందరూ కూడా హారతిని ఆగబెట్టుకోండి. సువర్చలా చేత హనుమంతుని స్వామికి వడమాలను అలంకరిస్తున్నటువంటి రాజగోపాల్ గారితో ఇప్పుడు శ్రీరామచంద్రమూర్తి పూజలు. అభివత్రాజవతనాన్యరుషాభిధేను హనుమత్ పరివార రామచంద్రమూర్తి స్వామికి ఛాయామి పురుష ఏవేదం సర్వం యద్భూతం యచ్చ భవ్యం సుతామృతత్వజ్ఞాత్యయే తస్మాజ్ఞాస్తమృత పద్యాం ముఖాన్నింద్రశ్చాగ్నిశ్చాణి విచిత్య ధీరः నామాని కృత్వా అభివదన్ యదాస్తే ధాతా పురస్తాద్యముదాజహార.